ॐ श्रीसुब्रह्मण्यस्वामिने नमः हे स्वामिनाथकरुणाकरदीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्लीसनाथमम देहि करावलम्बम् देवादिदेवसुतदेवगणादिनाथ देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपादा देवर्षि नारदमुनीन्द्रसुगीतकीर्ते वल्ली सनातमम देहि करावलम्बं किल रोगहरिन्, तस्मत्प्रदानपरिपूरितभक्तकामा श्रुत्यागमप्रणववाच्यनिजस्वरूपा वल्ली सनातमम दीहि करावलम्बम् क्रौञ्चा सुरेन्द्रपरिकण्डनशक्तिशूला श्रीकुण्डलीशद्रुततुण्डशिकीन्द्रवाहा वल्लीसनातममदेहि करावलम्बम् देवादिदेवरथमण्डलमद्य वेद्या देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य वल्ली सनातममदेहि करावलम्बम् हरादिरत्नमणियुक्तकिरीटहरा केयूरकुण्डलसत्कवचाभिरामा हे वीरतारकजयामरबृन्दवन्द्या वल्ली सनातमम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतो यै पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मुनीन्द्रै पट्टाभिषिक्तहरियुक्तपरासनाता सनाता वल्लीसनादमम करावलम्बम् श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं भक्त्वा तु मामवकलादरकान्तिकान्त्या वल्ली सनातममदेहि करावलम्बम् सुब्रह्मण्याष्टकं पुण्यं ये पठन्ति द्विजोत्तमः మాయంతి సుబ్రహ్మణ్య ప్రసాద సుబ్రహ్మణ్యాష్టకమిదం పాత్రుత్ పఠే కోటి జన్మకృతం పాపం తత్క్షణేవ్య ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి